भविष्यपुराणम् उत्तरपर्व सप्तदशाधिकशततमोऽध्यायः। विष्टिव्रतमाहात्म्यवर्णनम्। युधिष्ठिरोवाच कृष्णकेयं जनैः सर्वैर्विष्टिर्भद्रेति चोच्यते। कस्यात्मजेयं किं रूपा पूज्यते च कथं जनैः। श्रीकृष्णोवाच सुतमार्तण्डदेवस्य छायया जनिता पुरा शनैश्चरस्य सोदर्या भगिन्यति भयङ्करी। सा जातमात्रा भुवनं ग्रस्तुं समुपचक्रमे। कृष्णाकरालवदना सितदंष्ट्रोर्ध्वमूर्धजा। निर्याति यदि कार्येन कश्चित् तस्य पुरस्थितः विघ्नं करोति स्वपातो भुञ्जानस्य स्थितस्य वा। यज्ञविघ्नकरी रौद्रा समाजोत्सवनाशिनी। नित्योद्वेगकरी रौद्रा विनाशयति सा जगत्। तां तु दुर्विनयासक्तां दृष्ट्वा देवो दिवाकरः चिन्तयामास कस्यापि यच्चाम्येनां समुद्यमाम्। चिन्तयामास कस्यापि यच्चाम्येनां सोमध्यमाम्। कन्या दुर्विनयाच्चेह पिता दोषेण गृह्यते। युवत्यास्तु ततो भर्ता तस्मात् भर्तृगृहं नयेत्। विचिन्त्यैवं सुतां भद्रां यस्य यस्य प्रयच्छति तेन मन्ति क्षणेनैव सुरराक्षसकिन्नराः। मण्डपं मण्डपारम्भे भुङ्क्त्वा भीषयते जनं। विवस्वांश्चिन्तयाविष्टः कस्येयं प्रतिपाद्यता। विरूपा दुष्टहृदया स्वेच्छाचारविहारिणी। दत्ताप्येषा न दोषाय भवतीह कथञ्चन। वितर्कयन्यावदेवाम् अस्ति देवो दिवस्पतिः। वितर्कयन्यायवदेवम् अस्ति देवो दिवस्पतिः। तावत्तया जगत्सर्वं दुष्टया समविद्रुतम्। अथ जगाम सवितुः पार्श्वे ब्रह्माण्डसम्भवः। कार्यं निवेदयामास विष्टिर्दौष्ट्यमशेषतः। भास्करस्तमोवाचाथ ब्रह्माणं भुवनेश्वरं। भवान् कर्ता च हर्ता च कस्मादेवं प्रभाषसे। एवमुक्तस्तदा ब्रह्मा भास्करेणामितद्युतिः। उवाच विष्टिमानाय श्रोषो भद्रे मयोदितुं। करणैः सह वर्तस्व भवबालवकौलवैः। सप्तमेऽर्धदिने प्राप्ते यदभीष्टं कुरुष्व तत्। यात्राप्रवेशमाङ्गल्य कृषिवाणिज्यकारणात् भक्षय स्वाभिमुखगान् नराणुन्मार्गगामिनः। उद्वेजनीयो नो हि जनो भवत्या दिवसत्रयम्। उद्वेजनीयो नो हि जनो भवत्या दिवसत्रयम्। पूज्य सुराणां त्वं दिवसार्धे भविष्यसि।
उल्लङ्घ्य ये प्रवर्तन्ते भद्रे त्वां निर्भया नराः तेषां विनाशयाशु त्वं कार्यमार्ये सुखी भव। एवमुक्त्वा गतो ब्रह्मा भद्राप्य भुवनत्रयं बभ्रामोद्भ्रान्तहृदया भीषयन्ति सुरासुरान्। एवमेष समुत्पन्ना विष्टिरिष्टविनाशिनी निवेदिता ते कौन्तेय तस्मात् तां परिवर्जयेत्। असितजलधवर्णा दीर्घनासो ग्रदंष्ट्रा विपुलहनुकपाला पिण्डिकाद्बद्धजङ्घा अनलशतसहस्रं चोद्गिरन्ति समन्तात् पतति भुवनमध्ये कार्यनाशाय विष्टिः। भानुसुता केतो शताग्रजाता कृष्णकुमूर्ति सततं कुचेला देवैर्नियुक्ता करणार्थसंस्था विष्टिस्तु सर्वत्र विवर्जनीया। मुखे तो घटिका पंच द्वे कंठे तो सदा स्थिते हृदि चैकादश प्रोक्ताश्चतस्रो नाभिमण्डले कट्यां पंचैव विज्ञेयास्तिस्रपुच्छे जयावहाः मुखे कार्य विनाशाये ग्रीवायां धननाशिनी हरि प्राणहराज्ञेया नाभ्यां तो कलहावः कट्यमर्थपरिभ्रंश विष्टिपुच्छे ध्रुवो जयः। पृथिव्यां यानि कार्याणि सुशोभानि यशोभानि च तानि सर्वाणि सिद्ध्यन्ति विष्टिपुच्छेन संशयः। धन्यदधिमुखी भद्रा महामारी खरानना कालरात्रिर्महारुद्रा विष्टिश्च कुलपुत्रिका भैरवी च महाकाली असुराणां क्षयङ्करी द्वादशैव तो नामानि प्रातरुत्थाय यः पठेत् न च व्याधिर्भवेत्तस्य रोगी रोगात् प्रमुच्यते ग्रहाः सर्वेऽनुकूलास्युर्न च विघ्नादि जायते। रणे राजकुले द्यूते सर्वत्र विजयी भवेत्। रणे राजकुले द्यूते सर्वत्र विजयी भवेत्। यश्च पूजयते नित्यं शास्त्रोक्तविधिना नरः तस्य सर्वार्थसिद्धिस्तो भवतीह न संशयः। एनोपवासविधिना व्रतेन च यशस्विनी पूजिततुष्टिमभ्येति तदेव कथयामि ते। यस्मिन् दिने भवेद्भद्रा तस्मिन्नहने भारत उपवासस्य नियमं कुर्यान्नारी नरोत्थवा। यदि रात्रौ भवेद्विष्टिरेकभुक्तं दिनद्वयं कार्यं तेनोपवासस्यात् इति पौराणिकी श्रुतिः। प्रहरस्योपरि यदा स्याद्विष्टि प्रहरत्रयं प्रहरस्योपरि यदा स्याद्विष्टि प्रहरत्रयं तत्रोपवासकर्तव्य एकभुक्तमतोऽन्यथा। सर्वौषध्युदकस्नानं सुगन्धमलकैरथ नद्यां तडागे तगृहे स्नानं सर्वत्र शस्यते। देवान् पितॄन् प्रीणयित्वा ततो दर्भमयीं शुभां
विष्टिं कृत्वा पुष्पधूपैर्नैवेद्येन च पूजयेत् होमं कृत्वा विष्टिनामैरष्टोत्तरशतं ततः भुञ्जीत दत्त्वा विप्राय तिलान् पायसमेव च सत्तिलां कृशरां भुक्त्वा पश्चात् भुञ्जीत कामतः छाया सूर्यसुते देवी विष्टिरिष्टार्थदायिने पूजितासि यथाशक्त्या भद्रे भद्रप्रदा भव पुष्पविधिनानेन दश सप्त यथाक्रमम् उद्यापनं ततः कुर्यात् पूर्ववत् पूज्य भामिनीं स्थापयित्वा यसे पीठे कृशरान्नं निवेद्य च परिधाप्य कृष्णयुगं स्तुत्वा मन्त्रेण तां पुनः ब्राह्मणाय पुनर्दद्याल्लोहं तैलं तिलांस्तथा कृष्णां सवत्सां गामेकां तथैकं कालकम्बलं दक्षिणां च यथाशक्त्या दत्त्वा भद्रां विसर्जयेत् य एवं करोति पार्थ सम्यक् भद्राव्रतं नरः विघ्नो न जायते तस्य कार्यारम्भे कदाचन राक्षसाश्च पिशाचा वा पूतना शाकिनीग्रहाः न पीडयन्ति तं मर्त्यं यो भद्राव्रतमाचरेत् न चैवेष्टवियोगस्यान् न हानिस्तस्य जायते देहान्ते याति सदनं भास्करस्य न संशयः सूर्यात्मजातिदयिता भगिनी शनेर्या मर्त्ये भ्रमत्यतिरथा करणक्रमेण तां कृष्णभासुरमुखीं समपोष्य विष्टिम् इष्टार्थसिद्धिम् अबुधोऽपि पुमानुपैति इष्टार्थसिद्धिमबुधोऽपि पुमानुपैति इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे विष्टिव्रतवर्णनं नाम 17शोत्तरशततमोऽध्यायः।